शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि हतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथं कृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिन् सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुन्द्यैनं भजति बसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरदीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। तदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासिः प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्यां प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामभ्यन्तः प्रभवति हि मोहाय मगताम्। धनुःपुष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोधनरथः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गत्वे लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीधामा करकलभकुम्भः सनणता परीक्षीणा मध्ये परिणतचरच्चन्द्रवदना धनुर्बाणान् पाशं सृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका। सुधा सिन्धुर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम्। महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगणिभमध्युष्टवलयं स्वमात्मानं कृत्वा सपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः
शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाक्षेत्रिवलयां त्रिरेखाभिः सार्धं तव शरणकोणाः परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रः कल्पन्ते कथमपि विरिञ्चि प्रवृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्राप अपि गिरिशसायुज्य पदवीम् वर्षीयांसं नयनविरसं नर्मस्तुजिडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविश्वस्य सिचयाः हठात् कृत्यत्काञ्च्यो विगलितदुकूलयुवतयः श्रितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि चतुष्षष्टिरितये मयूखास्तेषामाप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां परत्रसत्राण स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्षा मधुरीणाः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विधति सतां रञ्जनममी कवित्रिभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याध्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वी मरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य वनहरिणशालीननयनाः सहोर्वश्यावश्याः कतिकतिनगिर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं
शमयति शकुन्ताधिप इव जरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामा व्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महन्तः पश्यन्तो दधति परमाह्लादलहरीम् भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि सनिजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के हृतमभूत् यदेदत्त्वं ध्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के हृतमभूत् यदेदत्त्वं ध्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमम गृह्णाति शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो दहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तमं समकुटाः विरिञ्चिस्पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् इतन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपोजल्पशिल्पं सकलमपि मुद्राविरचना गतिः प्रादिक्षिण्यः क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायाः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे निदिशतमखाद्यादिविशदः कराळं यत्क्षेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं
प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिर्माध्याभिरभितो निषेवे नित्यत्वमहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितितस्तत्तत्सिद्धि पसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धा अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामः क्षितिरतरविः शीतकिरणः स्मरोऽहं सः चक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः श्रुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः वीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषित्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः अस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमाप्तं स्वं भूमि त्वयि परिणतायां नहि परं त्वमेव स्थि स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे आज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शशिकिरणसारूप्य सरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगन्मोन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादश गुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमध्यापय इव स्वादिष्ठाने उत वहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं ताञ्च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिर उपचारं रचयति
तटित्वं त्वं शक्त्वा तिमिरपरिपन्ते स्फुरणया स्फुरन्नानारत्नाभरणा परिणधेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणशबलं चन्द्रशकलं धनुःश्रौणासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवणं घनस्निग्धक्ष्णक्षं चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटीविटपिनाम् तनोतु क्षेमं नः तव वदनसौन्दर्यलहरे परीवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरीभारतिमिरा दिशां वृन्दैर्बन्दी कृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्यात् अलिकलभसस्त्रिभिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्य द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासाद् उभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्यूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचिरीम् विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ति दृष्टिस्ते बहुनगरिविस्तारविजया
ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अळिकनयनं किञ्चिदरुणम्. Thanks for watching Devotional Updates channel. Please like, share and subscribe to this channel for more updates. Thank you.